वन्दिते त्रिलोकशोकहारिणि प्रशर्णवक्त्रपङ्कजे निकुञ्जभुविलासिनि ब्रजेन्द्रभानुनन्दिनि ब्रजेन्द्रस्तुनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरी वीतानमण्डपस्थिते प्रवालवालपल्लव प्रभारुणङ्घ्रिकोमले वराभयस्फुरुत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गल प्रसङ्गभङ्गुरभ्रुवं सविभ्रमं ससंभ्रमं द्रुगन्तवाणपातनै निरन्तरं वशीकृत प्रतितनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम् तडित्सुवर्णचम्पक प्रदीप्तगौरविग्रहे मुखप्रभापरास्तकोटि शारदिन्दुमण्डले विचित्रचित्रसञ्चर चकोरशावलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम् मदोन्मदाति यौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्य कामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशेषहावभाव धीरहीरहारभूषिते प्रभूतशातकुम्भ कुम्भकुम्भीकुम्भसुस्तनि प्रशस्तमन्दहास्य चूर्णपूर्णसौख्यसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मृणालवालवल्लरी तरङ्गरङ्गदोर्लते लताग्रलास्यलोल नीललोचनावलोकने ललल्लन्मिलन्मनोज्ञा मुग्धमोहिनाश्रिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् सुवर्णमल्लिकाङ्कित त्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गलीगुण त्रिरत्नदीप्तिदीधिते सलोलनीलकुन्तल प्रसूनगुच्छगुम्फिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् नीतम्बबिम्बलम्बमाना पुष्पमेखलागुणे प्रशस्तरत्नकिङ्कणी कलापमध्यमञ्जुले करीन्द्रशुण्डदण्डिका वरोहशोभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनेकमन्त्रनाद मञ्जुनूपुररावस्खलत् समाजराजहंसवंश निगणातिगौरवे विलोलहेमवल्लरी वीडम्बिचारुचङ्क्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनन्तकोटिविष्णु लोकनम्रपद्मजार्चिते हिमाद्रिजा पुलोमजा विरिञ्चजा वरप्रदे अपारसिद्धिरिद्धि दिग्धसप्तदाङ्गुलीनखे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मखेश्वरी क्रियेश्वरी सुधेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रवाणसांसनेश्वरी रामेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी ब्रजेश्वरी ब्रजाधिपे श्रीराधिके नमोस्तुते इति ममाद्भुतं स्तवं निशम्य भानुनन्दिनी करोतु सन्ततं जनं कृपाकटाक्षभाजनं भवेत् तदैव सञ्चित त्रिरूपकर्मनाशनं लभेत् तदा व्रजेन्द्र शूनो मण्डलप्रवेशनं राकायां च सिताष्टम्यां दशम्यां च विशुद्धदिः एकदश्यां त्रयोदश्यां य पठ्येश्चाधकसुधिः यं कामयते कामं तं तमाप्नोति साधकः राधा कृपाकटाक्षेण भक्तिः स्यात् प्रेमलक्षणा उरुदग्ने नाभिदग्ने रुद्दग्ने कण्ठदग्नके राधाकुण्डजले स्थिता य पठेत् साधकः सतं तस्य सर्वार्थसिद्धिः स्यात् वाक्सामर्थ्यं तथा लभेत् ऐश्वर्यं च लभेत् साक्षात् रुषा पश्यति राधिकां तेन सत्तक्षणादेव
तुष्टा दत्ते महावरं येन पश्यति नेत्राभ्यां तत्प्रियं श्यामसुन्दरं नित्यलीला प्रवेशं च ददाति श्रीप्रजाधिपः अतः परतरं प्रार्थ्यं वैष्णवस्य न विद्यते।